Sir, namaste, sir. Can you hear me, sir? Yes, I can hear you now. स्वागतं sir, स्वागतं. क्षन्तव्या sir, काचित् समस्या आपतिता अधुना कृतवती तत् समीचीनं जातम्। परन्तु सर्वे सूचिताः सन्ति वा अद्य? आम्, yes sir, yes sir. जनाः आम् sir. अधुना वैशेषिकदर्शनस्य द्रव्यलक्षणम् आरभ्यते। तत्र एतावत्पर्यन्तं साधर्मवैधर्मप्रकरणे पदार्थानां षण्णां पदार्थानां क्रमशः साधर्म्यं निरूपितम्। षण्णां पञ्चानां चतुर्णां त्रयाणां प्रथमत्रयस्य अनन्तरम् अन्तिमत्रिकस्य इत्येवं रूपेण साधर्म्यप्रकरणं अस्माभिः विचारितम्। अधुना द्रव्यमारभ्य साधर्म्यं निरूप्यते, अर्थात् द्रव्यस्य साधर्म्यं द्रव्यलक्षणं प्रथमं निरूप्यते। पंचदशं सूत्रं क्रियावत् समवायिकारणमिति द्रव्यलक्षणम्। क्रियावत् गुणवत् समवायिकारणम् इति द्रव्यलक्षणम्। द्रव्यलक्षणम् इत्यस्य द्रव्यस्य असाधारणधर्मः इति प्रकारः इत्यर्थः। अर्थात् क्रियावत् इति इत्युक्ते प्रकारः, अर्थात् क्रियावत्वम् इति परिवसति। क्रियावत् गुणवत् समवायिकारणम् इति इत्युक्ते एवं रूपेण द्रव्यलक्षणम् इत्यर्थः। क्रियावदिति द्रव्यलक्षणम् इत्यस्य अर्थः क्रियावत् प्रकारे द्रव्यलक्षणम्। क्रियावत् प्रकारः नाम क्रियावत् प्रकारो नाम धर्मः, क्रियावत् धर्मः नाम क्रियावत्वम्। एवञ्च क्रियावत्वं द्रव्यलक्षणम् इत्युक्तं भवति। इति शब्दः प्रकारार्थे अत्र स्वीकर्तव्यः। एवञ्च क्रियावत् गुणवत् समवायिकारणं इति इत्युक्ते व्याकरणत्वं च द्रव्यलक्षणम्। तत्र एवञ्च द्रव्यलक्षणम् अत्र आरब्धम्। क्रियागुणवत् इत्यस्य क्रियाश्च गुणाश्च विद्यन्ते अस्मिन्निति क्रियागुणवत्। एवञ्च द्रव्ये क्रियाः भवन्ति, गुणाः भवन्ति, द्रव्यं समवायिकारणं च भवति इत्युक्तम्। अत्र अस्ति कश्चित् विशेषः। क्रियास्तावत् द्रव्ये सर्वेषु द्रव्येषु न भवन्ति। एवमेव यथा आकाशादि चतुष्टये क्रिया नास्ति। आकाशे, काले, दिशि, आत्मनि च क्रिया नास्ति। एवञ्च क्रियावत्वं द्रव्यलक्षणम् इत्युक्ते आकाशादिचतुष्टये अव्याप्तिर्भवति। अतः उपस्कारकारेण किमुच्यते? लक्षणशब्दः अत्र चिह्नवचनः, चिह्नम् इत्यर्थः। चिह्नम् इत्युक्ते साक्षात् सर्वेषां धर्मः क्रिया इति अर्थः, अपि तु क्रिया एकं सूचकं चिह्नं भवति। यद्यपि सर्वेषु द्रव्येषु नास्ति, तथापि क्रियाम् उपस्कृत्य वयं द्रव्यम् इति वक्तुं शक्नुमः। इति यत्र यत्र क्रिया दृश्यते तत्र अवश्यं द्रव्यत्वं वक्तुं शक्यते। यत्र यत्र द्रव्यत्वं तत्र क्रियावत्वम् इति नास्ति, अपि तु यत्र यत्र क्रिया तत्र अवश्यं द्रव्यत्वं भवति। तद्दृष्ट्या लक्षणम् इत्युक्ते
यत्र द्रव्यलक्षणम् इत्युक्ते सर्वेषु द्रव्येषु अस्ति इति अर्थः, अपि तु यत्र क्रिया तत्र द्रव्यत्वं भवत्येव इति दृष्ट्या क्रिया चिह्नवचनः इति चिह्नं सूचकम् इत्यस्मिन् अर्थे द्रव्यलक्षणशब्दः स्वीकर्तव्यः इति तेन व्याख्यातम्। एवञ्च क्रिया यद्यपि सर्वत्र न भवति तथापि तत् द्रव्यस्य चिह्नं भवितुम् अर्हति। एवमेव गुणाः अपि यद्यपि सर्वेषु द्रव्येषु गुणाः सन्ति तथापि प्रथमक्षणे द्रव्येषु गुणाः न सन्ति। आद्यक्षणे द्रव्यं गुणवन् न भवति। किमर्थम् इत्युक्ते द्रव्यस्य उत्पत्त्यनन्तरं द्वितीयक्षणे गुणोत्पत्तेः, प्रथमक्षणे गुणाभावात् द्रव्यम् अगुणं तिष्ठति। आद्यक्षणे द्रव्यं निर्गुणं निष्क्रियं च तिष्ठति इति न्यायः। एवञ्च तर्हि गुणवत्वं कथं द्रव्ये भवति इति प्रश्ने कृते तत्र गुणवन्निष्ठ जातिमत्वम् इति पर्यन्तम् अनुधातव्यम्। अथवा गुणः अपि चिह्नमात्रमेव, आद्यक्षणे यद्यपि नास्ति द्वितीयक्षणे उत्पत्तिसद्भावात् गुणवत्वं भवत्येव इति कृत्वा, अथवा गुणवन्निष्ठ जातिमत्वं, गुणवती या जातिः सा जातिः द्रव्यत्वजातिः सर्वत्र अस्ति इत्यर्थः। आद्यक्षणेपि उपलभ्यते एव इत्यर्थः। एवञ्च द्रव्य क्रियावत् गुणवत्, क्रियावत्वं गुणवत्वम् इति द्रव्यस्य लक्षणमिति लक्षणद्वयम् उक्तम्। समवायिकारणम् इत्यपि अन्यलक्षणम् उक्तम्। किमर्थम् उक्तम् इत्युक्ते यत्र यद्यपि क्रियावत्वे गुणवत्वे च ईषदव्याप्तिः दृश्यते, परन्तु समवायिकारणत्वम् इत्युक्ते सर्वदैव समवायिकारणत्वं भवत्येव। द्रव्यं यद्यद्द्रव्यं तत् किञ्चित् अन्यत् द्रव्यान्तरम् उत्पादयति चेत् समवायिकारणत्वम्, अथवा गुणान्तरं गुणं प्रति वा कारणत्वम् अस्ति, क्रियां प्रति वा कारणत्वम् अस्ति इत्यतः समवायिकारणत्वं तु द्रव्यस्य भवत्येव। अतः समवायिकारणत्वम् इति सर्वद्रव्य असाधारणलक्षणं भवति इति कृत्वा समवायिकारणत्वम् इति तृतीयं लक्षणं तत्र उक्तम्। एवञ्च द्रव्यलक्षणं किं जातं? क्रियागुणवत् समवायिकारणं। समवायिकारणं नाम समवायसम्बन्धेन द्रव्यस्य वा गुणस्य वा कर्मणो वा यत् कारणं भवति तत् समवायिकारणम्। यद्यपि समवायिकारणम् अन्यत् किमपि न भवत्येव, द्रव्यम् एकमेव समवायिकारणं। समवायसम्बन्धेन गुणः द्रव्ये उत्पद्यते, समवायसम्बन्धेन क्रिया द्रव्ये उत्पद्यते, समवायसम्बन्धेन द्रव्यं द्रव्ये उत्पद्यते। सर्वमपि समवायसम्बन्धेन द्रव्ये एव वर्तते, अन्यत्र नास्ति। तस्मात् समवायिकारणत्वं द्रव्यमात्रस्य लक्षणम्, अन्यत्र कुत्रापि नास्ति। तथा एतद् असाधारणधर्म्यं द्रव्ये भवत्येव इति सूत्रकारस्य आशयः। गुण द्रव्याश्रयी गुणवान्, द्रव्याश्रयी अगुणवान्, संयोग विभागेषु श्रूयते वा? द्रव्याश्रयी अगुणवान् संयोग विभागेषु अकारणम् अनपेक्षः इति गुणलक्षणम्। द्रव्याश्रयी अर्थात द्रव्यम् आश्रयितुं शीलमस्ति, द्रव्याश्रयित्वम् अर्थात द्रव्ये आश्रयते। द्रव्याश्रयी इत्युक्ते केवलं गुणः द्रव्याश्रयी न भवति खलु, द्रव्येपि द्रव्याश्रयित्वम् अस्ति। यतः द्रव्येपि द्रव्याश्रयित्वं भवति इत्युक्ते अगुणवान्। द्रव्यं तावत् यद्यपि द्रव्ये आश्रयते,
यथा पटरूपद्रव्यं तन्तुरूपद्रव्ये आश्रयते, घटरूपद्रव्यं कपाले आश्रयते। एवञ्च द्रव्याश्रयित्वं द्रव्येऽपि भवति, तद्वारणाय अगुणवान् इत्युक्तम्। अगुणवान् इत्युक्ते द्रव्यं द्रव्याश्रयी भवति चेदपि गुणवान् न भवति, अगुणवान् न भवति, गुणवान् एव भवति। तस्मात् अगुणवान् इति विशेषणदानेन द्रव्यस्य निषेधः। द्रव्याश्रयित्वं द्रव्येऽप्यस्ति तन्निषेधाय अगुणवत्वम् इत्युक्तं। द्रव्यं च गुणवत्, अगुणवान् इति न भवति। तर्हि कर्मणि आयातं, कर्मणि गुणः नास्ति, कर्मणि गुणः न भवति, द्रव्याश्रयित्वं भवत्येव। तस्मात् द्रव्याश्रयित्वम् अगुणवत्वं कर्मणि आयातम् इत्युक्ते संयोगविभागेषु अकारणम् इत्युक्तम्। संयोगविभागं प्रति, संयोगविभागौ प्रति कारणं भवति क्रिया। क्रियाद्वारा संयोगः विभागस्य जायते। यत्र यस्मिन् द्रव्ये परिस्पन्दरूपा क्रिया जायते तद्द्रव्यम् अग्रे गच्छति। यदा च गच्छति तदानीं पूर्वसंयोगः पूर्वस्मात् प्रदेशात् विभागः जातः, उत्तरसंयोगः जातः। एवञ्च संयोगविभागौ प्रति क्रिया कारणं भवति इत्यतः संयोगविभागयोः अकारणत्वं क्रियायां नास्ति, क्रियायाः निराकरणम्। तर्हि संयोगविभागौ प्रति अकारणत्वं गुणेषु अस्ति। तस्मात् द्रव्याश्रयित्वम् अगुणवत्वं संयोगविभागेषु अकारणत्वं च गुणेषु संभवति। एव संयोगविभागेषु अकारणत्वं संयोगविभागयोः कथं भवति? संयोगः अपि विभागं प्रति कारणं भवति, विभागः संयोगं प्रति कारणं भवति। यत्र विभागो जायते तत् उदाहरणं, यदि फलस्य वृक्षात् विभागः जातश्चेत् उत्तरदेशेन संयोगः जायते, एवञ्च विभागः संयोगं जनयति, एवं संयोगः अपि विभागं जनयति। एवञ्च संयोगविभागयोः कारणत्वम् अस्ति एव संयोगविभागौ प्रति इत्युक्ते अनपेक्षः इत्युक्तम्। यद्यपि संयोगविभागौ कारणं भवतः, तथापि सापेक्षौ तयोः क्रियासापेक्षत्वेनैव तयोः संयोग, द्रव्यसापेक्षत्वेनैव क्रियासापेक्षत्वेनैव तयोः संयोगविभागजनकत्वं, न तु साक्षात् केवलं कर्मणस्तु तत्र सापेक्षत्वमस्ति। अनपेक्षत्वं तावत् एतस्य गुणानां भवति। क्रियायाः सापेक्षत्वं भवति, गुणानाम् अनपेक्षत्वं भवति इत्यतः अनपेक्षः इत्युक्तम्। एवञ्च द्रव्याश्रयी अगुणवान् संयोगविभागेषु अकारणत्वम् अनपेक्षः इति गुणलक्षणम् इति जातम्। एवं एकद्रव्यम् अगुणं संयोगविभागेषु अनपेक्षकारणम् इति कर्मलक्षणम्। यद्यपि एकद्रव्याश्रयत्वं गुणानां न भवति, यथा संयोगश्चेत् द्रव्यद्वयापेक्षं भवति, द्रव्यद्रव्याश्रयं भवति, संयोगः द्रव्यद्वयाश्रितः। एवञ्च एकद्रव्याश्रितत्वं तावत् कर्मणः एव भवति, क्रियायाः एव भवति। क्रिया तावत् द्रव्यद्वयाश्रिता न भवति। एकद्रव्यम् एकद्रव्याश्रयी गुणो न भवति। परन्तु एकद्रव्याश्रितत्वं केषु गुणेषु अस्ति इत्युक्ते सत्यं, तदर्थम् अगुणम्। एकद्रव्याश्रितं केषु गुणेषु अस्ति, तथापि एकद्रव्याश्रितत्वं द्रव्ये भवति खलु इत्युक्ते अगुणम् इत्युक्तम्। एकद्रव्यतत्वं द्रव्येपि भवति, तद्वारणार्थम् अगुणम् इत्युक्तम्। एकद्रव्यम् इत्यनेन गुणनिराकरणम्, अगुणम् इत्यनेन द्रव्यनिराकरणम्, संयोगविभागेषु अनपेक्षकारणम्।
यद्यपि संयोगविभागेषु कारणत्वमस्ति, अकारणत्वं नास्ति, परन्तु सापेक्षकारणत्वमेव कारणमेव भवति। तदपि क्रियापि संयोगविभागजनकजननकाले किञ्चिदपेक्षैव संयोगविभागो जनयति, न तु अनपेक्षं कारणं न भवति। संयोगविभागेषु क्षम्यतां, संयोगविभागेषु अनपेक्षकारणत्वं कर्मणः अस्ति। यथा क्रियामात्रेण संयोगः विभागस्य जायते इत्यतः अनपेक्षकारणत्वमेव आयातम्। संयोगविभागेषु अनपेक्षकारणम् इति कर्मलक्षणम्। एवञ्च एतेषां त्रयाणां द्रव्यगुणकर्मणां यल्लक्षणमुक्तं तल्लक्षणं तत्तद् द्रव्याणां कर्मणां गुणानां च साधर्म्यं भवति। एवं रूपेण एकैकस्य यल्लक्षणं तत् तद्गणस्य सामान्यं भवति, तत् सामान्य साधर्म्यं भवति, इतरेषाम् वैधर्म्यं भवति इति ज्ञातव्यम्। द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यम्। इतः परम् अन्येषां त्रयाणाम् अर्थात् सामान्यविशेष अभावानां समवायानाम् अपि लक्षणमुच्यते। द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यम्। द्रव्यगुणकर्मणां द्रव्यगुणकर्म इति त्रयाणामपि कारणं तावत् द्रव्यं, यतः अन्यत् किमपि कारणं नास्ति। द्रव्यस्य गुणस्य कर्मणश्च समवायकारणं द्रव्यमेव। एवञ्च द्रव्यगुणकर्मणां सामान्यं किम् इत्युक्ते कर्मणामपि द्रव्यसमवायिकारणकत्वम्, अर्थात् द्रव्यं समवायिकारणं येषां भवति इत्यतः द्रव्यसमवायिकारणकत्वम् एतेषां त्रयाणां साधर्म्यम्। द्रव्यं समवायिकारणं येषां तानि समवायिकारणानि द्रव्यसमवायिकारणत्वम् अथ द्रव्यसमवायिकारणकत्वम् एतेषां त्रयाणां सामान्यं साधारणधर्मः। एवमेव गुण असमवायिकारणकत्वं त्रयाणां साधारणधर्मः। गुणः असमवायिकारणं द्रव्येपि भवति। यथा पटजनने द्वयोः बहूनां तन्तूनां संयोगः एव कारणं, तस्मात् पटजननेपि गुणः असमवायिकारणं। गुणजननेपि गुणः असमवायिकारणं। यथा पटे रूपं जायते तन्तुरूपकारणतः, असमवायिकारणम्। एवञ्च रूपजननेपि असमवायिकारणं रूपं। द्रव्यजनने अवयवी संयोगः असमवायिकारणं। क्रियाजननेपि असमवायिकारणं गुणः एव। एवञ्च क्रियाजननेपि असमवायिकारणं गुणः, द्रव्यजननेपि असमवायिकारणं गुणः, गुणजननेपि असमवायिकारणं गुणः इत्यतः सर्वेषामपि गुण असमवायिकारणकत्वम् अस्ति इति तच्च साधारणधर्मः इत्युक्तम्। संयोगविभागवेगानां कर्म समानम्। संयोगविभागवेगानां कर्म कारणं। कस्यचित् एकस्य कर्मणः अनेक कार्यकारित्वं। संयोगविभागवेगकारणं
अर्थात् संयोग विभाग वेग जनकत्वं कर्मणः लक्षणं। संयोग विभाग वेग जनकत्वं कर्मणः लक्षणं। कर्म समानं भवति। एवञ्च अग्रे वयं पश्यामः एतावत्पर्यन्तं किं द्रव्यगुणकर्मणामेव त्रयाणामेव अस्माभिः पृथक् साधर्म्यं निरूपितं। तदनन्तरं त्रयाणां मिलित्वापि साधर्म्यं प्रकारान्तरेण निरूपितम्। अत्र केचन प्रश्नाः पृष्टाः, पूर्वमपि प्रश्नाः पृष्टाः। तान् प्रश्नान् स्वीकर्तुं शक्नोमि चिन्तितवान्, परन्तु प्रश्नकर्ता अद्य नास्ति इत्यतः एतद् विषयम् अहं त्यजामि। वैशेषिकभाष्यस्य कश्चन भागः अस्माभिः पठनीयः इत्यासीत्, यतः सः भागः मध्ये परित्यक्तः अस्माभिः। क्षित्यादि आरभ्य अर्थात् पृथिव्यादिकम् आरभ्य तत्र साधर्म्यवैधर्म्यप्रकरणं द्रष्टव्यं। तेन अस्माभिः द्रव्यप्रकरणं परित्यज्य द्रव्यप्रकरणस्य अन्तः अस्माभिः गन्तुं शक्यते इति दृष्ट्या भाष्यं एकवारं पठामश्चेत् तदनुगुणम् अग्रे अत्रापि सूत्रेपि अस्माभिः अग्रे गन्तुं शक्यते इत्यतः तदस्माभिः द्रष्टुं शक्यते। चित्युदक आत्मनां चतुर्दश गुणवत्वम्। पृथिव्यादि पंचानामपि भूतत्व इंद्रिय प्रकृतित्व बाह्यैकैकेन्द्रियग्राह्य विशेषगुणवत्वानि इति पर्यन्तम् अस्माभिः भाष्यं पठितम्। अधुना अग्रिमः विषयः चतुर्णां पृथिवी अप तेजो वायूनां चतुर्णां द्रव्यारम्भकत्व स्पर्शवत्वे इति साधर्म्यम्। वस्तुतः एतद् अत्र यदुच्यते केचन साधर्म्यविशेषाः भाष्ये उपलभ्यन्ते, सूत्रे सूचिताः सन्ति। एतत् पठनात् परं सूत्रेपि केचन उपलभ्यन्ते, केचन तत्र नासन्ति, तादृशाः अपि सन्ति। अतः एतत् भाष्यप्रकरणं सम्पूर्णं पठित्वा वयं तत्र सूत्रप्रकरणं गन्तुं शक्नुमः। चतुर्णाम् अर्थात् पृथिवी तेजः जलं तेजः वायुश्चेति चतुर्णां द्रव्यारम्भकत्वं स्पर्शवत्वम् अर्थात् द्रव्यांतर आरंभकत्वं नाम द्रव्यांतर कारणत्वम्। आकाशादि पंचकं द्रव्यांतरं न जनयति। आकाशम् आकाशान्तरं न जनयति। कालदिक्कालो द्रव्यांतरं न जनयतः। एवमेव मनः अपि द्रव्यांतरं न जनयति। द्रव्यारम्भकत्वं नाम द्रव्य समवाय कारणत्वम्। समवाय संबंधेन द्रव्यांतरोत्पादकत्वं यदस्ति तत् पृथिव्यप्तेजो वायूनामेव। एवञ्च परमाणवः दणुकं, दणुकानि त्रिणुकाम्, एवं क्रमेण क्रमशः द्रव्यारम्भकत्वम् एतेषु चतुर्षु दृश्यते। ततः द्रव्यारम्भकत्वम् एतेषां चतुर्णां साधर्म्यम्। एवमेव स्पर्शवत्वं। पृथिव्यां स्पर्शः अस्ति, जले तेजसि जले स्पर्शः अस्ति, शीतस्पर्शः, तेजसि उष्णस्पर्शः, वायु अनुष्णाशीतस्पर्शः। एवञ्च पृथिव्यां जले तेजसि वायौ च स्पर्शवत्वम् अस्ति इत्यतः स्पर्शवत्वमपि साधारणधर्मः।
अथ त्रयाणां पृथिव्यप्तेजो पृथिव्यप्तेजसां प्रत्यक्षत्व रूपवत्व द्रवत्वानि पृथिव्यप्तेजसां प्रत्यक्षत्वम् अस्ति वायोः प्रत्यक्षत्वं नास्ति आकाशादिक पञ्चकस्यापि प्रत्यक्षत्वं नास्ति प्रत्यक्ष विषयत्वं नास्ति रूपवत्वं वायुम् आरभ्य रूपवद्द्रव्यं किमपि न भवति वायोः रूपं नास्ति आकाशे रूपं नास्ति दिक्कालयोः रूपं नास्ति मनसि रूपं नास्ति आत्मनि रूपं नास्ति द्रवत्वानि द्रवत्वमपि वायुमारभ्य कस्मिन्नपि द्रव्ये द्रवत्वं नास्ति द्रव्यत्वम् अस्ति द्रवत्वं नास्ति द्रवत्वं नाम द्रवण गुणः यस्य गुणस्य सत्वे वस्तु द्रवति तत्र पृथिवी द्रवति जलं द्रवति तेजः द्रवति सुवर्णं तेजः द्रवरूपं भवति परन्तु एतत् त्रीणि विहाय अन्यानि द्रव्याणि द्रवरूपाणि न भवन्ति वायुः द्रवरूपः न भवति आकाशस्तु न भवति एवञ्च द्रवरूपत्वं द्रवत्वम् इति गुणः त्रयाणामेव भवति द्वयोः पृथिवी तेजस् पृथिवी अपो पृथिवी जलयोः द्वयोः गुरुत्वं यतः तेजसि गुरुत्वं नास्ति तेजसि भारः न भवति गुरुत्वं नास्ति द्वयोरेव गुरुत्वं भवति अतः गुरुत्वात् उपरिष्टात् अधः पतति जलं पतति पृथिवी पतति वायुः न पतति आकाशादिकं तु न पतत्येव एवञ्च उपरिष्टात् अधःपातः केवलं पृथिव्याः एवं जलस्य च अत एव गुरुत्वं द्वयोरेव रसवत्वं रसः अपि रसः इति धर्मः गुणः पृथिव्यामस्ति तेजसि अस्ति पृथिव्यामस्ति जले अस्ति परन्तु वायौ वा जल तेजसि वा रसः नास्ति तस्मात् द्वयोः गुरुत्वं रसवत्वं च भूतात्मनां विशेषगुणवत्वं भूतानि भूतानि कानि भवन्ति पृथिवी अप तेजस् वायु आकाश इति भूतानि पंचभूतानि एवम् आत्मा षष्ठः इत्येतत् षण्णां कृते षण्णां साधारणधर्मः वैशेषिकगुणवत्वं वैशेषिकगुणवत्वं विशेषगुणवत्वं यदस्ति विशेषो व्यवच्छेदः विशेषाय स्वाश्रयस्य इतरेभ्यो व्यवच्छेदाय प्रभवन्ति इति वैशेषिकाः गुणाः वैशेषिका गुणाः इत्युक्ते स्वाश्रयम् इतरेभ्यः व्यवच्छेदयन्ति इति तादृशाः गुणाः के भवन्ति इत्युक्ते विशेषगुणाः केचन भवन्ति यथा रूपादयः रूपं गन्धः रसस्पर्शः रूपं गन्धः रसस्पर्शः स्नेहः सांसिद्धिको द्रवः बुद्ध्यादि भावनान्ताश्च अमी वैशेषिका गुणाः वैशेषिक गुणाः के भवन्ति इत्युक्ते बुद्ध्यादि भावनान्ताश्च बुद्धि रूप रस गंध स्पर्श शब्द रूप रस गंध स्पर्श शब्दाः तदनन्तरं स्नेहः सांसिद्धिकः द्रवत्वं तदनन्तरं बुद्धि सुख दुःख इच्छा द्वेष धर्माधर्मादिषु संस्कारः बुद्ध्यादि भावनान्तश्च धर्माधर्मादिषु भावनाख्य संस्कारः इति षट् एवञ्च एतत् एते गुणाः एव वैशेषिकाः गुणाः इत्युच्यन्ते किमर्थम् इत्युक्ते इतरेभ्यः स्वाश्रयम् इतरेभ्यः व्यावर्तयन्ति एते विशेषयन्ति व्यावर्तयन्ति रूपमस्ति चेत् इतरेभ्यः व्यावर्तते अन्य धर्माः इतरस्मात् तेषां व्यावर्तनं न कुर्वन्ति रूपम् इदं नीलम् इदं शुक्लम् इति रूपेण रसः यतः रसः विशेषः भवति खलु अयं मधुरः अयं कटुः इत्येवं क्रमेण कषायः एवं क्रमेण भेदं सम्पादयन्ति स्वाश्रये एते गुणाः रूपं रसः स्पर्शः अयम् अनुष्णः अयम् उष्णः इत्येवं क्रमेण रूपरस गन्धः दुर्गन्धः सुगन्धः इति क्रमेण
शब्दः अपि अयं कठोरशब्दः अयं मृदुशब्दः इत्येवं क्रमेण शब्देनापि वैलक्षण्यं सम्भवति अथवा शब्द एव वैलक्षण्यं सम्पादयति आकाशस्य इतरस्मात् अन्यथा कोऽपि अन्यः गुणः नास्ति तस्मात् सांसिद्धिकद्रवत्वं स्वारस्यकरद्रवत्वम् इत्यर्थः सहजं द्रवत्वं जले यदस्ति तत् स्नेहः पृथिव्यां जले च वर्तते एवञ्च एतादृशाः बुद्ध्यादिभावनान्तश्च ज्ञान सुखदुच्छेद इच्छाद्वेष धर्माधर्म संस्कार रूपाः ये धर्माः सन्ति ते विशेषं द्रव्यान्तरात् व्यावर्तयति तस्मात् वैशेषिकाः गुणाः इत्युच्यन्ते एतेषाम् आश्रयीभूताः षडेव अतएव दिक् काल आका दिक् काल आत्म दिक् काल दिक्कालयोः पश्यन्तु दिक्कालयोः पृथक्करणं कर्तुं न शक्यते अस्माभिः किमर्थम् इत्युक्ते तत्र तादृशगुणाः न सन्ति दिक्कालयोः पृथक्त्वं सम्पादयति अतएव तत्र वैशेषिकगुणाः न सन्ति इत्यर्थः विशेषगुणाः साश्रये भेदसम्पादकाः गुणाः न सन्ति यद्यपि दिक् अन्यकारणेन सिद्ध्यति कालः अपि अन्यकारणेन सिद्ध्यति अनुमानान्तरमस्ति प्रमाणान्तरमस्ति ततः प्रमाणभेदात् तयोः भेदः स्वीकर्तव्यः परन्तु दृश्यमानगुणभेदात् तयोः भेदः वक्तुं न शक्यते अतएव एतानि द्रव्याणि पृथिव्यादिपञ्चकम् आत्मा आत्मा इत्येतत् षट् त्यक्त्वा अन्यानि द्रव्याणि कानि मनः एवं कालः दिक् मनः दिक्कालमनांसि इति त्रीणि वैशेषिकगुणवन्ते न भवन्ति विशेषगुणवन्ते न भवन्ति तस्मात् एतानि विहाय अन्यानि द्रव्याणि विशेषगुणवन्ती भवन्ति इत्यतः एतेषां विशेषः एतेषां परस्परं भेदः दृश्यते इत्यर्थः क्षित्युदकात्मनां चतुर्दशगुणवत्वम् अस्ति क्षितिः उदकम् आत्मा जलं क्षितौ चतुर्दशगुणाः सन्ति के चतुर्दशगुणाः क्षितौ भवन्ति वयं गणितुं शक्नुमः के सन्ति रूपं रसः गन्धः स्पर्शः रूपरसगन्धस्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व स्नेह शब्द बुद्धि सुख दुखेच्छा द्वेष प्रयत्न धर्माधर्म संस्कारः आहत्य त्रयोदश जातम् चतुर्दश गुणवत्वं कथं पुनरेकवारं गणयामः रूपं रसः गन्धः स्पर्शः रूपरसगन्धस्पर्श शब्द रूपरसगन्धस्पर्श शब्दं परित्यज्य रूपरसगन्धस्पर्श शब्द स्नेह रूपरसगन्धस्पर्श संख्या गुरुत्वं परित्यक्तमेव एवञ्च गुरुत्वं स्वीक्रियते आहत्य चतुर्दश सम्यक् भानुप्रकाशेन उक्तं सम्यक् एवञ्च गुरुत्वं यदि परित्यज्यते स्वीक्रियते तर्हि चतुर्दश एवमेव जलेपि चतुर्दश द्रवत्वं स्वीकृत्य एवमेव आत्मन्यपि कानि त्यक्तं रूपं नास्ति रूपरसगन्ध स्पर्श शब्दः नास्ति परन्तु तत् स्थाने आत्मनि बुद्धि सुख दुःखेच्छा द्वेष इति पञ्चगुणाः सन्ति आहत्य अन्यगुणाः समानाः एवञ्च आत्मन्यपि चतुर्दश गुणाः भवन्ति आकाशात्मनाम् आकाशे आत्मनि च क्षणिक एकैकदेशवृत्ति गुणविशेष विशेषगुणवत्वम्
आकाशे शब्दः क्षणिकः एकस्मिन् क्षणे उत्पद्यते द्वितीये क्षणे तिष्ठति तृतीये क्षणे नश्यति अर्थात् द्विक्षणावस्थायित्वम् अंगीकृतम् तदेव क्षणिकत्वं नाम वैशेषिकमते वैशेषिकमते क्षणिकत्वं नाम बौद्धमतवत् क्षणैकम एकक्षणमात्रवृत्तित्वं नास्ति प्रथमक्षणे उत्पत्ति द्वितीयक्षणे स्थितिः तृतीयक्षणे नाशः आहत्य द्विक्षणावस्थायित्वम् अंगीकृतम् तदेव क्षणिकत्वं नाम वैशेषिकमते एवञ्च क्षणिकत्वम् इति एकः एकदेशवृत्तित्वं बहुदेशवृत्तित्वं नास्ति एकदेशवृत्तित्वमपि विशेषगुणस्य शब्दः एकस्मिन् देशे अस्ति सर्वत्र आकाशे नास्ति एवम् आत्मनि अपि बुद्धिः क्षणद्वयमेव तिष्ठति तृतीयक्षणे बुद्धिर्न भवति बुद्धिर्नश्यति गुणान्तरम् आगच्छति एवमेव शरीरदेशावच्छेदनेव गुणस्य बुद्धेः उत्पत्तिः न तु सर्वत्र एवञ्च क्षणिक एकदेशवृत्ति विशेषगुणः नाम शब्दः बुद्धिः तद्वत्त्वम् आकाशात्मनोः भवति अथ दिक्कालयोः दिक् दिशां कालस्य च पंचगुणवत्वं किं भवति पंचगुणाः के भवन्ति इत्युक्ते संख्या दिशि संख्या वर्तते एकत्व संख्या परिमाण पृथक्त्व संयोगः विभागः रूपरसगन्धस्पर्शादिकं नास्ति रूपं रसः गन्धः स्पर्श शब्द बुद्धि सुख दुःखेच्छा द्वेषादिकमपि नास्ति अतः अवशिष्ट पंचधर्म चतुर्दश विहाय अवशिष्ट पंच पृथक्त्वं संख्या परिमाणं पृथक्त्वं संयोगः विभागः परत्वम् इति पंचगुणाः आकाश काल दिक्कालयोः भवति द्रव्यादीनां गुणानां च कर्मणां च सर्वेषाम् उत्पत्तिमतां निमित्तकारणत्वम् अस्ति दिक्कालयोः निमित्तकारणत्वं भवति निमित्तकारणं दिक्कालो तस्मात् निमित्तकारणत्वं सर्वेषां सर्वकार्याणां निमित्तकारणत्वं दिक्कालयोः इति साधारणधर्मः क्षितितेजसोः नैमित्तिकद्रवत्वयोगः सांसिद्धिकद्रवत्वं जलमात्रे परन्तु नैमित्तिकद्रवत्वम् इत्यस्ति निमित्तं पुरस्कृत्य यदा वयं जलम् उष्णं कुर्मः तदानीं पृथिव्यां रसः द्रवत्वं भवति पृथिवी द्रवति अन्यथा न द्रवति यथा किमपि ऐस् क्रीम् तत् स्थाप्यते चेत् तत् स्वयमेव मेल्ट् भवति यदा निमित्तकं द्रवत्वम् इत्यर्थः एवञ्च क्षितौ तेजसि सुवर्णम् अग्निसंयोगे सत्येव द्रवत्वं प्राप्नोति तस्मात् नैमित्तिकद्रवत्वं क्षितौ तेजसि च परन्तु सांसिद्धिकद्रवत्वं जले एवं सर्वत्र साधर्म्यं विपर्ययाद् वैधर्म्यं च वाच्यमिति द्रव्यासङ्करः साधर्मवैधर्म्यं किमर्थम् उच्यते इत्युक्ते एकत्र साधर्म्यम् अपरत्र वैधर्म्यं तत् अपरेषां वैधर्म्यम् एतस्य कथनेन द्रव्य असङ्कर्यं द्रव्याणां साङ्कर्यं न भवति अर्थात् साङ्कर्यं नाम अभेदः एकं द्रव्यं द्रव्यान्तरात् भिद्यते किमर्थम् एतादृश साधर्मवैधर्म्य कारणात् तस्मात् साधर्मवैधर्म्य निरूपणं किमर्थम् इत्युक्ते द्रव्येषु असाङ्कर्य प्रतिपादनाय इति प्रशस्तपादभाष्यं द्रव्यपर्यन्तम् अस्माभिः साधर्मवैधर्म्य प्रकरणम् अत्र पठितम् अग्रे वयं पश्यामः अधुना अत्र कोऽपि प्रश्नः नास्ति कोऽपि प्रश्नः अस्ति चेत् अस्मान् प्रष्टुं शक्नुवन्ति श्रीमता धवल्लुपटेल महोदयेन कश्चन प्रश्नः पृष्टः अस्ति तत् व्योमवत्याम् अहं तं भागम् उद्घाटयामि व्योमवती ग्रन्थे 24 गुणाः इत्येवं रूपेण
चतुर्विंशतिर्गुणाः इत्यपि तत्र बहु प्रसिद्धं। रूपरसगन्धस्पर्शसंख्यापरिमाणपृथक्त्वादीनां संख्यानां गुणानां संख्या परिगणिता तत्र चतुर्विंशतिः। तत्र एकः प्रश्नः तत्र पृष्टः, संख्यापि गुणत्वेन स्वीक्रियते, गुणेषु संख्या अस्ति चेत् गुणानां सगुणत्वं स्यात्, परन्तु गुणाः निर्गुणाः इत्युच्यन्ते भवति। गुणानां निर्गुणत्वं नैयायिकैः वैशेषिकैः स्वीक्रियते। कथं गुणानां वैशेषिकमतिरीत्या निर्गुणत्वं यदि भवन्तः तत्र अङ्गीकुर्वन्ति, गुणान् अङ्गीकुर्वन्ति, तर्हि कथं तेषां निर्गुणत्वं, संख्याम् अङ्गीकुर्वन्ति चेत् कथं निर्गुणत्वम् इति कश्चन प्रश्नः सामान्यः भवति। व्योमवती ग्रन्थे अयं प्रश्नः स्वीकृतः, तत्र विचारः कृतः। तस्मिन् विचारे जिज्ञासा प्रकटिता इत्यतः तं भागम् अहं पठिष्यामि। अथ निर्गुणत्वात् गुणानां संख्यायोगः अनुपन्नः। गुणानां निर्गुणत्वात् संख्यानां योगः सम्बन्धः अनुपन्नः। गुणेषु संख्या कथम् आयाति, चतुर्विंशतिर्गुणाः इति कथम् इति प्रश्नः। तत्र चतुर्विंशतिर्गुणाः इति प्रयोगः न्यूनाधिकसंख्याव्यवच्छेदाय इत्युक्तम्। अर्थात् न्यूनसंख्यापि नास्ति, अधिकसंख्यापि नास्ति, चतुर्विंशतित्वम् अस्ति इति अङ्गीकृतम्। तत्र चतुर्विंशतित्वम् अङ्गीकृतं चेत् संख्यापि अङ्गीकृता भवति खलु इति प्रश्नस्य आशयः। तत्र समाधानं न, संख्यायोगः तत्र न भवति, उपचाराभ्युपगमात्। एवं चतुर्विंशतिर्गुणाः इति यः प्रयोगः सः औपचारिकः प्रयोगः। उपचारः नाम कस्यचित् धर्मस्य अभावेपि तद्धर्मकथनम् उपचारः। यथा जनान् वयम् उपचरामः, कथम् उपचरामः? ओ अयं तावत् अनुदारः इति। अनुदारे पुरुषे उदारः इति अयं तु साक्षात् भगवान् रामः इति औपचारिकः अयं प्रयोगः। साक्षात् भगवान् रामः नास्त्ययं, भवितुं नार्हति, परन्तु रामस्य बहवो गुणाः अत्र सन्ति इति हेतोः बहूनां गुणानाम् अभावेपि केषाञ्चित् गुणानां सत्त्वेन अयं साक्षात् रामः इति कथनं यथा उपचारः, यथा च एतस्याः प्रेयस्याः कमलमिति कमलम् इत्युक्तं। कमलमिति कथं? यत् कमलं नास्ति खलु इति चेत् उपचारः। अर्थात् तद्गुणयोगित्वेन, तत्समानगुणयोगित्वेन उपचारप्रयोगः क्रियते। उपचारः नाम मुख्ये बाधकसद्भावे, मुख्यार्थे बाधकमस्ति चेत् तदानीं प्रयोगः उपचारः प्रयोगः, औपचारिकः प्रयोगः इत्युच्यते। यद्यपि तत्र साक्षात् रामत्वं नास्ति, तथापि साक्षात् रामः इति कथनं यदस्ति तत् मुख्यार्थे बाधकसद्भावात् यत् गुणकथनमस्ति तत् उपचारमात्रम् इत्युक्तं। तर्हि चतुर्विंशतित्वसंख्याभावेपि चतुर्विंशतित्वकथनं यदस्ति तद् उपचारः। स च निमित्तापेक्षः इति असाधारणधर्मयोगो निमित्तम्। अत्र तावत् उपचारः यः भवति सः निमित्तापेक्षः। एवमेव औपचारिकप्रयोगः कर्तुं न शक्यते खलु अस्माभिः। यत्र कश्चन अयं रामः इति कथनं कुत्र युज्यते? कश्चिद्वा रामस्य गुणः यस्मिन् भवति तस्मिन् अयं रामः इति कथनं युज्यते। रावणे तावत् अयं साक्षात् रामः इति वक्तुं न शक्यते। विरुद्धगुणसम्पन्ने यथा अयं रामः इति वक्तुं न शक्यते, रावणे रामः इति वक्तुं न शक्यते, तथा निर्गुणे कथं संख्यारूपगुणः बोधयितुं शक्यते? स च निमित्तापेक्षः इति असाधारणधर्मयोगः निमित्तम्। कश्चन असाधारणधर्मः तत्र अस्ति इति वक्तव्यम्, अन्यथा
चतुर्विंशतित्वाभावेपि कोऽपि असाधारणधर्मः गुणेषु अस्ति इति कृत्वा अस्माभिः तद्वक्ता औपचारिकप्रयोगः कर्तव्यः भवति। असाधारणधर्मयोगः तत्र निमित्तं स्यात् उपचारप्रयोगे। यत्र हि संख्या उपलब्धा, यत्र संख्या अस्ति तत्र असाधारणसंख्याबोधनाय चतुर्विंशति इति कथनम् उचितम्। उदाहरणं द्रव्येषु नवद्रव्याणि इत्युक्तं समुचितं। यथा द्रव्येषु संख्यारूपः गुणः अस्ति, नव इति कथनम् असाधारणधर्मयोगः। यत्र च संख्या एव नास्ति, यथा रामेतरपुरुषे ईषत् औदार्यं भवति। ईषत् रामगुणः कश्चिदस्ति, तेन कारणेन अयं रामः इति वक्तुं शक्यते। परन्तु सर्वथा रामगुणहीने रावणे अयं रामः इति यथा वक्तुं न शक्यते, तथा यत्र संख्या उपलब्धा तत्र असाधारणधर्मयोगोऽस्ति, तत्स्मरणात् अध्यारोपः प्रवर्तते। अत्र व्यापकं तु निमित्तम् अर्थक्रियाजनकत्वम्। नैकार्थसमवायः तस्य अव्यापकत्वात्। यत्र यत्र संख्या उपलब्धा तत्र असाधारणधर्मयोगोऽपि भवति इत्यतः तत्स्मरणात् अध्यारोपः युज्यते। कुत्र यथा ईषद्गुणः उपलब्धः इत्येतत् कृत्वा अयं साक्षात् रामः इति यथा उपचारः, तत्स्मरणात् उपचारः अध्यारोपः प्रवर्तते, तथा अत्रापि कर्तुं शक्यते। अत्र कर्तुं न शक्यते। व्यापकं तु निमित्तम् अर्थक्रियाकारित्वम्, अर्थक्रियाजनकत्वम्। नैकार्थसमवायः अत्र प्रकृते कथं वक्तव्यम्, औपचारिकप्रयोगः कथं करणीयः, समर्थनीयः इति चेत् अत्र प्रकृते अर्थक्रियाजनकत्वं वा निमित्तं वक्तव्यम्। असाधारणधर्मयोगः तावत् न भवति, तत्तु निराकृतम्। अर्थक्रियाजनकत्वं वा भवद्भिः वक्तव्यम्। किमपि अन्यत् किमपि अर्थक्रिया जायते, किमपि प्रयोजनमस्ति इति वक्तव्यम्। तदानीं वा कथञ्चित् समर्थयितुं शक्यते। अत्र एकार्थसमवायसम्बन्धं पुरस्कृत्य वयं कुर्मः। यथा एकस्मिन्नेव देशे गुणः अपि अस्ति, एकस्मिन्नेव द्रव्ये, उदाहरणं द्रव्ये गुणाः सन्ति, तत्रैव चतुर्विंशतित्वसंख्या अपि अस्ति। अतः एकस्मिन् अर्थे समवायसम्बन्धेन सद्भावात् चतुर्विंशतित्वं युज्यते इति केनचित् समर्थितं। कथम् इत्युक्ते चतुर्विंशतित्वसंख्या स्वाश्रयः गुणः द्रव्यं, चतुर्विंशतित्वसंख्याश्रयः द्रव्यं, तदाश्रिताः गुणाः, एवं चतुर्विंशतित्वसंख्याश्रय द्रव्याश्रितत्वं गुणेषु अस्ति। ततः एकार्थसमवायसम्बन्धेन चतुर्विंशतित्वसंख्या गुणेषु अस्ति इति कृत्वा अस्माभिः औपचारिकप्रयोगः सम्बन्धः कर्तुं शक्यते इति यदि उच्यते, तस्य अव्यापकत्वात्। तत् सर्वत्र न सम्भवति एवं रीत्या, केवलं यथा कथञ्चित् सर्वत्र एवं रीत्या दूरसम्बन्धः वक्तुं शक्यते। तस्मात् प्रयोजनं विना भवद्भिः एवम् औपचारिकप्रयोगः कथं शक्यते इति प्रश्नस्तु तिष्ठति। गुणकर्मणामेव एकार्थसमवायः, तथा हि गुणकर्मणामेव एकार्थसमवायः न सामान्यादीनामिति अव्यापकम् उपचारे अनिमित्तम् एतदस्ति। अव्यापकत्वं किमर्थम् उक्तम् एकार्थसमवायस्य इत्युक्ते, एवं गुणकर्मणोः एकार्थसमवायः वक्तुं शक्यते। द्रव्ये गुणः अपि अस्ति, कर्म अपि अस्ति, तथा तयोः एकार्थसमवायः वक्तुं शक्यते। परन्तु सामान्यादीनाम् एवमेव उच्यते चेत् तर्हि चतुर्विंशतित्वसंख्यायाः आश्रयः द्रव्यं, द्रव्ये सामान्यम् आश्रयते, तत् चतुर्विंशतिः सामान्यानि इति वदन्तु, वक्तुं शक्यते वा? एवम् एकार्थसमवायसम्बन्धमात्रेण गुणे कर्मसु कथञ्चित् संख्यायोजनेपि सामान्येषु
एवं रूपेण परमपरं द्विविधं सामान्यम् इत्यत्र सामान्य अमन्यस्य एवं रूपेण संख्यासम्बन्धं परिकल्प्य 24 सामान्यानि 25 सामान्यानि इति वक्तुं शक्यते वा अथवा समवाये वक्तुं शक्यते वा अथवा विशेषेषु वक्तुं शक्यते वा एवञ्च सामान्य विशेष समवायेषु एकार्थ समवाय संबंधं स्वीकृत्य यथा गुणसंबंधः कल्पयितुं न शक्यते तथा गुणकर्मणोऽपि एकार्थ समवाय संबंधं पुरस्कृत्य संख्या संबंधः कल्पयितुं न युक्तः इति प्रश्नः। नापि धर्मरूप संख्या तद्व्यतिरेके प्रसिद्धस्य प्रतिषेधस्य वक्ष्यमाणत्वात् नास्ति। गुणरूप संख्या अत्र नोच्यते, गुणरूप संख्यायाः कथनम् उद्दिष्टं नास्ति, तद् वक्तुं न शक्यते। अपि तु धर्मरूप संख्या उच्यते, अर्थात् संख्या द्विविधा, गुणरूपा धर्मरूपा च। यथा सामान्य विशेष सामान्यमिति स्वीकृतं, सामान्यं यथा तथा चतुर्विंशतित्वमिति कञ्चित् सामान्यं, तादृश चतुर्विंशतित्व सामान्य रूपः कश्चन धर्मः उपाधि, यथा नैके उपाधयः स्वीकृताः भवन्ति, विषयत्वम् अभिधेयत्वम् आधेयत्वम् आश्रयत्वम् इति गुणाः न सन्ति, एते धर्माः भवन्ति। एवञ्च धर्माः द्विविधाः, गुणाः इतरे च। गुणरूपधर्माः संख्याः गुणरूपधर्माः द्रव्ये भवन्ति, परन्तु धर्मरूपाः संख्यास्तावत् इतरे सन्ति। तादृशधर्माः गुणेपि भवितुमर्हन्ति, यथा आश्रयत्वादिकं भवति तथा। नापि धर्मरूप संख्या तद्व्यतिरेके प्रतिषेधस्य वक्ष्यमाणत्वात्, तत्रापि अस्माभिः प्रतिषेधः क्रियते। धर्मरूपसंख्यायाः कल्पना कर्तुं न शक्यते इत्यपि शास्त्रकारेण पुनः उच्यते। एवञ्च कथम् एतद् वक्तव्यम् इति चेत् पुनः अन्येषामपि मतम् कालः जातः, अन्येषामपि मतम् उपन्यस्य तस्माद् उपचरित एव गुणादिषु एकादिव्यवहारो व्याख्येयः इति अग्रे कथयति। तत्समाधानं पञ्चनिमेषेषु समापयामः। अन्ये तु विशेषण विशेष्य भावेनैव संख्यात्र विशेषणम् इति उपचारासंभवं मन्यन्ते। विशेषण विशेष्य भावः संख्यात्र विशेषणं विशेषण विशेष भावापन्नेन, न तु विशेषण विशेष्य भावः अस्ति तस्य अर्थः संख्या द्रव्य अस्ति इति नार्थः। विशेषण विशेष्य भावः अस्ति इत्येतावता कश्चन संख्यारूपः धर्मः तत्र अस्ति इति नास्ति। तदभावेपि विशेषण विशेष्य भावः सम्भवति द्वयोर्मध्ये। बहूनां वाक्ये बहूनां पदानां परस्पर विशेष विशेषणभावः भवति, तस्य अर्थः तत् धर्मरूपेण तस्मिन् धर्मिणि तिष्ठति इति नार्थः। धर्मधर्मिभावः नास्ति, विशेषण विशेष्य भावः अन्यः, धर्मधर्मिभावः अन्यः। तत्र बहुत्र दृश्यते। यथा उदाहरणं क्रियायां सर्वविशेषणानि भवन्ति, सर्वाणि क्रियायां विशेषणानि भवन्ति, सर्वाणि कारकाणि क्रियायां विशेषणानि भवन्ति। किं तावता क्रियायां ते धर्मरूपाः सन्ति वा? न सन्ति। तस्मात् कारकाणि क्रियायां विशेषणानि भवन्ति चेदपि यथा ते धर्माः न भवन्ति क्रियायाः, तथा चतुर्विंशतिर्गुणाः इति गुणेषु चतुर्विंशतिः इति संख्या विशेषणं भवति चेदपि तस्य गुणानां धर्मः इति न भवति इत्यपि व्याख्यातम्। तथा हि तदपि सम्यक् नास्ति। संख्या विशिष्टज्ञानान्यथानुपपत्य विशेषण विशेषभावस्य द्रव्ये इव गुणादौ च अविशेषोपलब्धेः उपचारः कथम्? संख्या विशिष्ट ज्ञान अन्यथानुपत्य, संख्या विशिष्ट ज्ञानं नास्ति चेत् विशेषण द्रव्ये यथा गुणस्य विशेषणत्वेन प्रयोगः न भवति। यथा नीलो घटः, नीलं वस्तु इत्येवं क्रमेण सर्वत्रापि यथा गुणः तत्र गुणविशिष्टतया द्रव्यसद्भावात् गुणः विशेषणमपि अस्ति, तत्र धर्मोऽपि भवति इति यथा उच्यते तथा अत्रापि संख्या विशिष्टज्ञान अन्यथानुपत्ते। यथा अन्यत्र द्रव्यादिषु व्यवहारः तत् समानव्यवहारः इत्यतः अत्रापि विशेषण विशेष्य भावः
अविशेषोपलब्धेः यथा द्रव्ये गुणः तथा गुणे चतुर्विंशतिः इति व्यवहारस्य कोऽपि विशेषः नास्ति इत्यतः उपचारः कथमिति भवद्भिः वक्तुं न शक्यते। संयुक्तं समवेतं वा विशेषणमिति नियम अनभ्युपगमाच्च। केवलं संयुक्तं समवेतमेव विशेषणमिति नास्ति। यत्किमपि विशेषणं भवितुमर्हति इति ते समर्थयन्ति। अन्येपि अर्थात् ये विशेषणत्वं स्वीकुर्वन्ति ते समवेतं संयुक्तम् इत्मात्रं विशेषणं न भवति, अन्यदपि विशेषणं भवति इति कृत्वा ते समर्थनं कुर्वन्ति। तदपि सम्यक् नास्ति। नैतदेवं गुणकर्मसामान्यानां समवेतानामेव विशेषणत्वोपलब्धिः। लोके तावत् अन्येषां त्यजन्तु, गुणानां कर्मणां सामान्यानां यदि विशेषणत्वम् अस्ति चेत् तद्धर्मे एव पर्यवस्यति। यथा इदं द्रव्यम् इत्युक्ते द्रव्यत्वं विहाय द्रव्यं न भवति। इमौ द्वौ इत्युक्ते द्वित्वं विहाय इमौ द्वौ न भवतः। इदं चलति इत्युक्ते चलनक्रियां विहाय चलति इति वक्तुं न शक्यते। एवञ्च द्रव्यगुणकर्म सामान्यानां यदि प्रयोगः अस्ति चेत् तत्र विशेषणत्वम् अस्ति चेत् तद्धर्मत्वमपि स्वीकरणीयमेव। धर्मत्वं विहाय तेषां विशेषणत्वम् अस्ति इति वक्तुं न शक्यते। अन्येषां भवतु नाम, परन्तु एतेषां वक्तुं न शक्यते। एवञ्च 24 गुणाः इति कथनेन अवश्यं भवद्भिः 24 संख्या विशेषणत्वरूपेण वा भवतु धर्मरूपेण भवतु तत् संवेतः एव भवेत्, संख्या संवेता भवेत्। न च गुणेषु निर्गुणतया संख्यासमवायः सम्भवति। गुणेषु तावत् गुणवत्वं नास्ति तथा संख्यासमवायः नास्ति। असमवेतानां गुणकर्मसंवान्यानां विशेषणत्वे मिथ्याज्ञानाद्यभावः। एवञ्च संवेतानामेव विशेषणत्वं सम्भवति, असमवेतानां विशेषणत्वमेव न सम्भवति। तद्विशिष्टज्ञानस्य उभयत्र विशेषात् इति वक्ष्यामः। तस्मात् एतेन एवं रूपेण विशेषणविशेष्यभावं पुरस्कृत्य केवलं विशेषणविशेष्यभावं पुरस्कृत्यापि एषः प्रयोगः साधयितुं न शक्यते। अपि तु अवश्यमेव द्रव्ये यस्मिन् पदार्थे गुणसम्बन्धप्रयोगः अस्ति तस्मिन् पदार्थे गुणः भवेदेव, धर्मरूपेण भवेदेव इत्यतः कथञ्चिदपि उपचारप्रयोगः साधयितुं न शक्यते। कथं तर्हि व्यवस्था इत्युक्ते अन्येन क्रमेण उपचारः साधयितुं न शक्यते, अपि तु एकस्मिन् एवं रूपेणैव, केन रूपेण अन्यक्रमेणैव। अर्थात् यत्र एते अन्यान्यमतानि निराकृत्य स्वमतम् उपस्थापयति। स्वमतं किम् इत्युक्ते मुख्ये बाधकसद्भावे उपचारः इत्येव अङ्गीकर्तव्यः। बाधकमस्ति वा उपचारः स्वीकर्तव्यः। उपचारार्थं किमपि अन्यत् समर्थनं न कर्तव्यं। मुख्ये बाधकमस्ति वा न वा इत्येव प्रद्रष्टव्यम्। प्रकृते गुणानां निर्गुणत्वात् संख्या तत्र नास्ति इत्यतः औपचारिकः अयं प्रयोगः इत्येव उचितं, न तु अन्यत् किमपि। अन्यमतेषु कथञ्चित् अन्येन प्रकारेण एकार्थसमवायेन अथवा धर्मरूपसंख्यां स्वीकृत्य अथवा विशेषणविशेष्यभावं स्वीकृत्य यत् प्रयोगसाधनम् अस्ति तद् उचितं नास्ति। अपि तु मुख्ये बाधकसद्भावे उपचारः इति स्वमतरीत्या एव अत्र संख्यायो निर्गुणेषु गुणेषु संख्याविशेषणं संख्यायाः प्रयोगः संख्यायोगं पुरस्कृत्य नास्ति, अपि तु मुख्ये बाधकसद्भावात् औपचारिकः अयं प्रयोगः इति अङ्गीकृत्य वक्तव्यम् इति व्योमवतीकारस्य आशयः। अर्थात् अत्र किं प्रतिपादितमनेन इत्युक्ते गुणाः 24 इति प्रयोगः स्वमतं स्वीकृत्य, अर्थात् गुणेषु संख्या
रूपः गुणः न सम्भवति इत्यतः यदि प्रयोगः अस्ति स च प्रयोगः बाधकसद्भावमात्रेण औपचारिकः स्वीकर्तव्यः इत्येव उक्तं, न तु अन्यद्रीत्या समर्थनं करणीयमिति। तेन गुणेषु संख्या अस्ति इति न प्रतिपाद्यते, अपि तु संख्याभावेपि संख्याप्रयोगः औपचारिकः इत्येव स्वीकर्तव्यमिति मूलकारस्य आशयः। अत्र कोऽपि प्रश्नः अस्ति चेत् पृच्छताम्, अन्यथा समापयामः। अस्तु, तर्हि अद्यतन कक्षा समाप्ता। धन्यवादः।